तनूजाय सार्वभौमाय मङ्गलम् यन्मङ्गलं सुपर्णस्य विनता कल्पयत्पुरा अमृतं प्रार्थयानस्य तत्ते भवतु मङ्गलम्। जानकी वरद गोविंद, सौमित्री वरद गोविंद। देवीं वाचमजनयन्त देवास्तां विश्वरूपाः पशवो वदन्ति सा नो मन्त्रेशमोर्जं दुहानाधेनुर्वा कस्मानुपसुष्टुतैतु अयं मुहूर्तः सुमुहूर्तोऽस्तु। रामचंद्र महाबाहो कोदंडकरशोभिता एकशिलापुरीनाधा जाम्बवत् सुप्रतिष्ठिता सूर्यवंश समुद्भूता इक्ष्वाकुकुलनन्दना वासिष्ठान्वय संभूता कौसल्यानन्दवर्धना सौमित्री गण संयुक्ता जानकी प्राणनायका रामतीर्थ समानीता सीताताप निवारका भगवच्छास्त्र संसेव्य देशिकाध्वसुपूजिता वासुदासनुत स्वामिन् अन्नमार्यादिवन्दिता जगतां क्षेमलाभाय कल्याणोत्सवमुत्तमम् राज्ञो राष्ट्रस्य वैकृतुः सर्वाभ्युदय साधनम् कर्तुमिच्छामि देवेश जानक्यां सह राघवा अनुज्ञां देहि मे राम विश्वशान्त्यैकहेतवे ध्रुवन्ते राजा वरुणो ध्रुवं देवो बृहस्पतिः ध्रुवन्द्र इन्द्रश्चाग्निश्चराजमधारयका ध्रुवं ध्रुवम्। ॐ नानाभूषणमण्डलेन्द्रधनुषा तम्भासमानं परम् श्रीभूमि निजविद्युता विलसितं कारुण्यपूर्णे क्षणम् वेदानां शिरसस्थितं गिरिवरं वेदान्तवेद्यं परम् सेवे राघवकालमेघमनिशं सर्वार्थसम्पत्प्रदम् अनेकविद्वज्जनरत्नपूर्णं वेदोदकं शास्त्रतरङ्गशोभितम् अलङ्घनीयं गुरुदैवतीर्थं सभासमुद्रं शिरसा नमामि। ओं नमस्तदसे नमस्तदसस्पतये नमः सखीनां पुरोगानां चक्षुषे नमो दिवे नमः पृथिव्यै सप्रदसभां मे गोपाय ये च सभ्याः सभासदः तानिन्द्रियावतः कुरु सर्वमायुरुपासताम्। सर्वेभ्यः श्रीवैष्णवेभ्यो वेदविद्भ्यो नमो नमः। अशेषे हे परिषद् भवत्पादमूले मया समर्पिताम् इमां सौवर्णीं यत्किञ्चित् दक्षिणां यथोक्तदक्षिणामिव स्वीकृत्य अस्य देवदेवस्य भगवतो नारायणस्य श्रियः पतेः पुरुषोत्तमस्य अगणितानेकदिव्यावतारस्य अस्मिन् एकशिलापुरी क्षेत्रे ध्रुवकौतुक उत्सवस्नवन बलिबेरात्मक पञ्चविग्रहैः अवतीर्णस्य अर्चावताररूपिणः श्री सीतासमेत श्री कोदण्डरामस्वामिनः प्रीत्यर्थं राजराष्ट्राभिवृद्ध्यर्थं श्रीपाञ्चरात्र दिव्यागमोक्तप्रकारेण कल्याणोत्सव कर्म कर्तुं योग्यता सिद्धिम् अनुगृहाण। दर्भेश्वासिनो दर्भान् धारयमाणः पवित्रवाणिः प्राणानाय विद्या पवित्रवाणिः प्राणानाय विद्या।